अथ इन्द्रकृतः श्रीरामस्तोत्रम्। इन्द्र उवाच भजेऽहं सदा राममिन्देवरापं भवारण्यदावानलाभाभिधानं भवानीरुदा भावितानन्दरूपं भवाभावहेतुं प्रवादि प्रपन्नम् सुरानीकदुःखौघनाशैकहेतुं नराकारदेहं निराकारमीड्यम् परेशं परानन्दरूपं वरेण्यं हरिं राममीशं भजे भारनाशम् प्रपन्नाखिलानन्ददोहं प्रपन्नं प्रपन्नार्तिनिःशेषनाशाभिधानम् तपोयोगयोगीश भावाभिभाव्यं कपीशादिमित्रं भजे राममित्रम् सदा भोगभाजां सुदूरे विभान्तं सदा योगभाजामदूरे विभान्तम् चिदानन्दकन्दं सदा राघवेशं विदेहात्मजानन्दरूपं प्रपद्ये महायोगमाया विशेषानुयुक्तो विभासीशलीलानराकारवृत्तिः त्वदानन्दलीला कथा पूर्णकर्णाः सदानन्दरूपा भवन्तीह लोके अहं मानपानाभिमत्तः प्रमत्तो न वेदाखिलेशाभिमानाभिमानः इदानीं भवत्पादपद्मप्रसादात् त्रिलोकाधिपत्याभिमानो विनष्टः स्फुरद्रत्नकेयूरहाराभिरामं तराभारभूतासुरानीकदावम् शरच्चन्द्रवक्त्रं न सत्पद्मनेत्रं दुरावारपारं भजे राघवेशम् सुराधीशनीलाभ्रनीलाङ्गकान्तिं विरातादिरक्षोवताल्लोकशान्तिम् किरीटादिशोभं पुरारातिलाभं भजे रामचन्द्रं रघूणामधीशम् लसच्चन्द्रकोटिप्रकाशादिपीठे समासीनमङ्के समाधाय सीताम् स्फुरद्धेमवर्णां तदित्पुञ्जभासां भजे रामचन्द्रं निवृत्तार्तितन्द्रम् भजे रामचन्द्रं निवृत्तार्तितन्द्रम्।